एकादशस्कन्धः अथ चतुर्थोऽध्यायः। रागं सिन्धुभैरवी। राजोवाच यानि यानीह कर्माणि यैर्यै स्वच्छन्दजन्मभिः चक्रे करोति कर्ता वा हरिस्तानि ब्रुवन्तु नः। द्रुमिण उवाच यो वानन्तस्य गुणानन्तान् अनुक्रमिष्यन् स तु बालबुद्धिः रजांसि मुमेर्गणयेत् कथञ्चित् कालेन नैव किल शक्तिधाम्नः। भूतैर्यदा पञ्चविरात्मसृष्टैः पुरं विराजं विरचय्य तस्मिन् स्वांशेन विष्टः पुरुषाभिधानम् अवापनारायण आदिदेवः। यत्कायेश भुवनत्रयसन्निवेशो यस्येन्द्रियैस्तनुभृतामुपयेन्द्रियाणि ज्ञानं स्वतश्वसनतु बलमोजैः सत्त्वादिभिः स्थितिलयोद्भव आदिकर्ताय आदावभूच तदृती रजसाम्यसर्गे विष्णुस्थितौ क्रतुपतिर्द्विजधर्मसेतुः रुद्रोऽप्ययाय तमसा पुरुषः स आद्य इत्युद्भवस्थितिलयाः सततं प्रजासु धर्मस्य दक्षदु विदर्यजनिष्ठमूर्त्यां नारायणो नरर्षिप्रवरप्रशान्तः नैष्कर्म्यलक्षणमुवाच चारकर्म योध्यापि चास्तऋषिवर्य निषेविताङ्गृहे इन्द्रो विशङ्क्य मम धाम जिगृक्षतीति कामन्ययुङ्क्तसगनं च बदर्युपाख्यम् गत्वाप्सरोगण वसन्त सुमन्दवातैः श्रीप्रेक्षणेषुभिरविद्यत तन्महिक्यः विज्ञाय शक्रगदमक्रमम् आदिदेवः रागप्रहस्य गदविस्मय यजमानान् मा वैष्णवो मदनमारुतदेवो गृह्णीतनो बलिम् अशून्यमिमं कुरुध्वम् इत्थं ब्रुवति अभयदे नरदेवदेवाः सव्रीडनं न शिरसस्तगृणं तमूचुः नैतद्विभो त्वयि परे विकृते विचित्रम् स्वारामधीरनिकरानतपादपद्मे त्वां सेवतां सुरकृता भगवोऽन्तरायाः त्वको विलङ्घ्य परमं व्रजतापदं ते नान्यस्य परिहिषि बलीन् ददतः स्वभागान् दत्ते पदं त्वम् अविता यदि विघ्नमूर्ध्ने क्षुत्रत्रिकालगुणमारुतजैग्यशैष्यान् अस्मानपारजलधीनगतीर्य केचित् क्रोधस्य यान्ति विफलस्य वशं पदेगो मज्जन्ति दुश्चरतपश्च मृतोत्सृजन्ति इति प्रगृणितां तेषां स्त्रियो अत्यद्भुतदर्शनाः दर्शयामास शुश्रूषां सच्चिदा कुर्वती रिपुः ते देवानुचरा दृष्ट्वा श्रियश्रीरिव रूपिणीः गन्धेन मुमुहुस्तासां रूपौदार्यहत श्रियः तानाह देवदेवेश प्रणतां प्रहसन्निव आसामेकदमां वृद्ध्वं सवर्णां सर्गभूषणाम् ओमित्यादेशमादाय नत्वादं सुरवन्दिनः ऊर्वशीमप्सरश्रेष्ठः पुरस्कृत्य दिवं ययुः इन्द्रायानम्य सदसि शृण्वतां त्रिदिवौकसा ऊचुर्नारायणबलं शक्रः तत्रासविस्मितः हंसस्वरूपी वदच्युतात्पयोगं दत्तः कुमारशभो भगवान् पितानः विष्णुः शिवाय जगतां कलयावतीर्णस्तेनाकृता मधुविदाश्रुतयो हयास्ये गुप्तोऽप्यये मनुरिरौषधयश्च मात्स्ये क्रौणे हतोदिचद उद्धरताम्बसक्ष्माम् कौर्मेदितूर्णी अमृतोन्मदने स्पृष्टे राहात् प्रपन्नम् इव राजममुञ्जदार्थम् संस्तुन्वतोऽब्धिपततान् श्रवणान् ऋषींश्च शक्रम् च वृत्रवदतस्तमसि प्रविष्टम् देवस्त्रियोऽसुरगृहे पिहिता अनाथा जग्ने सुनेन्द्रम् अभयाय सतां नृसिंहे देवासुरे युधि च दैत्यपतीं सुरार्ते हत्वान्तरेषु भुवनानि यददात्कलाभिः भूत्वा तवामन हिमा महरद्बलेक्ष्मां याच्याचरेण समदाददिते सुतेभ्यः निक्षत्रियामकृतकां च त्रिसप्तकृत्वो रामस्तु हैहयकुलाप्य भार्गवाग्भिः सोऽब्दिम्बबन्त दशवक्त्रमहंसलङ्कम् सीतापतिर्जयति लोकमलग्नकीर्तिः भूमेर्भरावतरणाय दुष्पजन्मा जातः करिष्यति सुरेरपि दुष्कराणि पादैर्विमोहयति यज्ञकृतो ददर्गान् शूद्रान् कलोक्षिति भुजौ न्यहनिष्यदन्ते एवं विधानि कर्माणि जन्माणि च जगत्पतेः भूरीनि भूर्यशसः वर्णितानि महाभुज इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे चतुर्थोऽध्यायः।
श्री हरये नमः श्री हरये नमः श्री हरये नमः सर्वत्र गोविंद नाम संकीर्तनम गोविंदा गोविंदा प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।